विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन् तस्मै श्रीगुरुमूर्तये नम इदं
श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम्। विश्वन्दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम्। पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन्। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयन्। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये।